सर्वेभ्यः नमो नमः। सुप्रभातं च। अथ भारतीये नाट्यशास्त्रे सामान्याभिनयं नाम 22तम अध्याये द्वितीयभागं शृणुमः। उपचारो यथा सत्वं स्त्रीणामल्पोऽपि हर्षतः महानप्यन्यथा युक्तो नैव तुष्टिकरो भवेत्। यथा सम्प्रार्थिता वाप्त्या रतिः समुपजायते स्त्रीपुंसयोश्चरत्यर्थमुपचारो विधीयते। धर्मार्थं हि तपश्चर्या सुखार्थं धर्म इष्यते। सुखस्य मूलं प्रमदास्तासु संभोग इष्यते। कामोपचारो द्विविधो नाट्यधर्मे विधीयते। बाह्याभ्यन्तरतश्चैव नारी पुरुष संश्रयः। आभ्यन्तरः पार्थिवानां स च कार्यस्तु नाटके। बाह्यो वेश्याकृतश्चैव स तु प्रकरणे भवेत्। तत्र राजोपचारं तु व्याख्यास्याम्यनुपूर्वशः। उपचारविधिं चैव कामतन्त्रसमुत्थितं। त्रिविधा प्रकृतिस्त्रीणां नानासत्त्वसमुद्भवा। बाह्या चाभ्यन्तरा चैव स्याद्बाह्याभ्यन्तरा परा। कुलीनाभ्यन्तरा ज्ञेया बाह्या वेश्याङ्गना स्मृता। कृतशौचा तु या नारी सा बाह्याभ्यन्तरा स्मृता। अन्तःपुरोपचारे तु कलजा कन्यकापि वा। न हि राजोपचारे तु बाह्यस्त्रीभोग इष्यते। आभ्यन्तरो भवेत् राज्ञो बाह्यो बाह्यजनस्य च। दिव्यवेशाङ्गनाभिश्च राज्ञां भवति सङ्गमः। कुलजा कामितं यच्च तज्ज्ञेयं कन्यकास्वपि। या चापि वेश्या साप्यत्र यथैव कुलजा तथा। इह कामसमुत्पत्तिर्नानाभावसमुद्भवा। स्त्रीणां वा पुरुषाणां वा उत्तमाधममध्यमा। श्रवणाद्दर्शनाद्रूपात् अङ्गलीलाविचेष्टितैः मधुरैः सम्प्रलापैश्च कामः समुपजायते। रूपगुणादिसमेतं कलादिविज्ञानयौवनोपेतं दृष्ट्वा पुरुषविशेषं नारी मदनातुरा भवति। ततः कामयमानानां नृणां स्त्रीणामथापि च कामभावेङ्गितानीह तज्ञः समुपलक्षयेत्। ललिताचलपक्ष्मा च सास्रा मुकुलितीक्ष्णा। स्रस्तोत्तरपुडा चैव काम्या दृष्टिर्भवेदिह। ईशल्संरक्तगन्धस्तु स्वेदबिन्दुविचित्रितः। प्रस्पन्दमानरोमाञ्चो मुखरागस्तु कामजः। काम्येनाङ्गविकारेण सकटाक्षनिरीक्षितैः तथाभरणसंस्पर्शात् कर्णकण्डूयनादपि। अङ्गुष्ठाग्रेण लिखनात् स्तननाभिप्रदर्शनात् नखनिस्तोदनाच्चैव केशसंयमनादपि। वेश्यामेवं विधैर्भावैर्लक्षयेन्मदनातुरां। कुलजायास्तथा चैव प्रवक्ष्यामीङ्गितानि तु। प्रहसन्तीमित्राभ्यां प्रततं च निरीक्षते। स्मयते सा निगूढं च वाचं चाधोमुखी वदेत्। स्मितोत्तरा मन्दवाक्या स्वेदाकारनिगूहिनी। प्रस्पन्दिताधरा चैव चकिता च कुलाङ्गना। एवं विधे कामलिङ्गैरप्राप्तसुरतोत्सवा
दशावस्थागतं कामं नानाभावैः प्रकाशयेत्। प्रथमे त्वभिलाषः स्यात्, द्वितीये चिन्तनं भवेत्, अनुस्मृतिस्तृतीये तु चतुर्थे गुणकीर्तनम्। उद्वेगः पञ्चमे प्रोक्तो, विलापः षष्ठ उच्यते, उन्मादः सप्तमे ज्ञेयो भवेद् व्याधिस्तथाष्टमे। नवमे जडता चैव, दशमे मरणं भवेत्, स्त्रीपुंसयोरेष विधलक्षणं च निबोधत। व्यवसायः समारब्धः, सङ्कल्पेच्छासमुद्भवः, समागमोपायकृतः, सोऽभिलाषः प्रकीर्तितः। निद्यादिविशति च मुहुः, करोति चाकारमेव मदनस्य, तिष्ठति च दर्शनपथे, प्रथमस्थाने स्थिता कामे। केनोपायेन सम्प्राप्ति, कथं वासौ भवेन्मम, दूती निवेदितैर्भावैरिति चिन्तां विनिर्दिशेत्। आकेकरार्थविप्रेक्षितानि वलयरशनापरामर्श, नीवीनाभ्यो सन्दर्शनं च कार्यं द्वितीये तु। मुहुर्मुहुर्निःश्वसितैर्मनोरथविचिन्तनैः, प्रद्वेषस्त्वन्यकार्याणाम् अनुस्मृतिरुदाहृता। नैवासने न शयने, धृतिमुपलभते स्वकर्मणि विहस्ता, तच्चिन्तोपगतत्वात् तृतीयमेवं प्रयुञ्जीत। अङ्गप्रत्यङ्गलीलाभर्वाक्चेष्टाहसिते नास्तन्यः सदृशस्तेनेत्येतत् स्यात् गुणकीर्तनम्। गुणकीर्तनोल्लसनकैलश्रुस्वेदापमार्जनैश्चापि, दूत्यविरहविस्रम्भैरभिनययोगश्चतुर्थे तु। आसने शयने वापि न तुष्यति न तिष्ठति, नित्यमेवोत्सुका यस्मात् उद्वेगस्थानमेव तत्। चिन्तानिःश्वासखेदेन हृद्दाहाभिनयेन च, तदेव कुर्यादत्यन्तम् उद्वेगाभिनये बुधः। इह स्थित इहासीन इह चोपगतो मया, इति तैस्तैर्विलपितैर्विलापं सम्प्रयोजयेत्। उद्विग्नात्यर्थमौत्सुक्यात् अधृत्याच्च विलापिनी, ततस्ततश्च भ्रमति विलापस्थानमाश्रिता। तत्संश्रितां कथां युङ्क्ते सर्वावस्थागतापि हि, पुंसः प्रद्वेष्टि चाप्यन्यान् यत्रोन्मादः स उच्यते। तिष्ठत्यनिमिषदृष्टिर्दीर्घं निःश्वसिति गच्छति ध्यानं, रोदिति विहारकाले नाट्यमिदं स्यात् तथोन्मादे। सामदानार्थसम्भोगैः कामी सम्प्रेषणैरपि, सर्वैर्निराकृतैः पश्चात् व्याधिः समुपजायते। मुह्यति हृदयं क्वापि प्रयाति शिरसश्च वेदना तीव्रा, न धृतिं चाप्युपलभते ह्यष्टममेवं प्रयुञ्जीत। पृष्टा न किञ्चित् प्रब्रूते, न शृणोति न पश्यति, हा कष्टवाक्या तूष्णीका जडतायां गतस्मृतिः। अकाण्डे दत्तहुङ्कारा तथा प्रशिथिलाङ्गिका, श्वासग्रस्ताननाच्चैव जडताभिनये भवेत्। सर्वैः कृतैः प्रतीकारैः यदि नास्ति समागमः, कामाग्निना प्रतीप्ताया जायते मरणं ततः। एवं स्थानानि कार्याणि कामतन्त्रं समीक्ष्य तु, अप्राप्तौ यानि कामस्य
वर्जयित्वा तु नैधनं विविधैः पुरुषोऽप्येवं विप्रलम्भसमुद्भवैः भावैरेतानि कामस्य नानारूपाणि योजयेत्। एवं कामयमानानां स्त्रीणां नृणामथापि वा सामान्यगुणयोगेन युञ्जीताभिनयं बुधः चिन्तानिश्वासखेदेन देहस्यायासनेन च तथानुगमनाच्चापि तथैवाध्वनिरीक्षणात् आकाशवीक्षणाच्चापि तथा दीनप्रभाषणात् स्पर्शनान्मोदनाच्चापि तथा चोपाश्रयाश्रयात् एभिर्नानाश्रयोत्पन्नैर्विप्रलम्भसमुद्भवैः कामस्थानानि सर्वाणि भूयिष्ठं सम्प्रयोजयेत्। स्रजो भूषणगन्धांश्च गृहाण्युपवनानि च कामाग्निना दह्यमानः शीतलानि निषेवते। प्रदह्यमानः कामार्तो बहुस्थानसमर्दितः प्रेषयेत् कामतो दूतीमात्मावस्था प्रदर्शिनीं। सन्देशं चैव दूत्यास्तु प्रदद्यान्मदनाश्रयं तस्येयं समवस्थेते कथयेद्विनयेन सा। अथावेदितभावार्थो रत्युपायं विचिन्तयेत् अयं विधिर्विधानज्ञैः कार्यः प्रच्छन्नकामिते। विधिं राजोपचारस्य पुनर्वक्ष्यामि तत्त्वतः आभ्यन्तरगतं सम्यक् काममन्त्रसमुत्थितं सुखदुःखकृतान् भावान् नानाशीलसमुत्थितान् यान्तान् प्रकुरुते राजा तांस्तान् लोकोऽनुवर्तते। न दुर्लभा पार्थिवानां स्त्यर्थमाज्ञाकृता गुणा दाक्षिण्यात्तु समुल्भूतः कामो रतिकरो भवेत्। बहुमानेन देवीनां वल्लभानां भयेन च प्रच्छन्नकामितं राज्ञा कार्यं परिजनं प्रति। यद्यप्यस्ति नरेन्द्राणां कामतन्त्रमनेकथा प्रच्छन्नकामितं यत्तु तद्वैरतिकरं भवेत्। यद्वामाभिनिवेशित्वं यतश्च विनिवार्यते दुर्लभत्वं च यन्नार्या सा कामस्य परागतिः। राज्ञा मन्दः पुरजने दिवा संभोग इष्यते वासोपचारो यश्चैषां स रात्रौ परिकीर्तितः। परिपाट्यां फलार्थे वा नवे प्रसव एव वा दुःखे चैव प्रमोदे च षडेते वासगा स्मृताः। उचिते वासके स्त्रीणां ऋतुकालेऽपि वा नृपैः द्वेष्याणामथ वेष्टानां कार्यं चैवोपसर्पणं। तत्र वासकसज्जा च विरहोत्कण्ठितापि वा स्वाधीनभर्तृका चापि कलहान्तरितापि वा खण्डिता विप्रलब्धा वा तथा प्रोषितभर्तृका तथाभिसारिका चैव ज्ञेया स्वष्टौ तु नायिकाः। उचिते वासके यात्तु रतिसम्भोगलालसा मण्डनं कुरुते हृष्टा सा वै वासकसज्जिता। अनेककार्यव्यासङ्गात् यस्यानागच्छति प्रियः तदनागमदुःखार्ता विरहोत्कण्ठिता स्मृता। सुरतातिरसैर्बद्धो यस्याः पार्श्वे तु नायकः सामोदगुणसम्प्राप्ता भवेत् स्वाधीनभर्तृका। ईर्ष्याकलहनिष्क्रान्तो यस्यानागच्छति प्रियः अमर्षवशसम्प्राप्ता
कलहान्तरिता भवेत् व्यासङ्गादुचिते यस्याः वासगेनागतः प्रियः तदनागमदुःखार्ता खण्डिता सा प्रकीर्तिता यस्यादूतीं प्रियः प्रेष्य दत्त्वा सङ्गेतमेव वा नागतः कारणेनेह विप्रलब्धा तु सा भवेत् नानाकार्याणि सन्धाय यस्या वै प्रोषितः प्रियः सारूढाळककेशान्ता भवेत् प्रोषितभर्तृका हित्वा लज्जां तु या श्लिष्टा मदेन मदनेन च अभिसारयते कान्तं सा भवेदभिसारिका अष्टवस्थासु विज्ञेया नायिका नाटकाश्रया एतासां चैव वक्ष्यामि काममन्त्रमनेकथा चिन्तानिश्वासखेदेन हृद्दाहाभिनयेन च सखीभिः सह सल्लापैरात्मावस्थावलोकनैः ग्लानिदैन्याश्रुपातैश्च रोषस्यागमनेन च निर्भूषणमृजात्वेन दुःखेन रुदितेन च खण्डिता विप्रलब्धा वा कलहान्तरितापि वा तथा प्रोषितकान्ता च भावानेतान् प्रयोजयेत् विचित्रोज्ज्वलवेषा च प्रमोदोद्योतिनातानना उदीर्णशोभातिशया कार्या स्वाधीनभर्तृका वेश्यायाः कुलजायाश्च प्रेष्यायाश्च प्रयोक्तृभिः एभिर्भावविशेषैस्तु कर्तव्यम् अभिसारणं समदा मृदुचेष्टा च तथा परिजनावृता नानाभरणचित्राङ्गी गच्छेत् वेश्याङ्गनाशनैः संलीना स्वेषु गात्रेषु त्रस्ता विनमितानना अवगुण्ठनसंवीता गच्छेत्तु कुलजाङ्गना मदस्खलितसंलापा विभ्रमोद्फुल्ललोचना आविद्धगतिसञ्चारा गच्छेत् प्रेष्या समुद्धतं गत्वा सा चेद्यता तत्र पश्येत् सुप्तं प्रियं तदा अनेन तूपचारेण तस्य कुर्यात् प्रबोधनम् अलङ्कारेण कुलजा वेश्या गण्डैस्तु शीतलैः प्रेष्यातु वस्त्रव्यजनैर्बोधयेत् च इदं प्रियम् कुलाङ्गनानामेवायं नोक्तः कामाश्रयो विधिः सर्वावस्थानुभाव्यं तु यस्माद्भवति नाटकम् नवकामप्रवृत्तायाः क्रुद्धाया वा समागमे सापदेशैरुपायैस्तु वासकं सम्प्रयोजयेत् नानालङ्कारवस्त्राणि गन्धमाल्यानि चैव हि प्रियायोजितभुक्तानि निषेवेदमुदान्वितः न तथा भवति मनुष्यो मदनवशः कामिनीमलभमानः द्विगुणोपजातहर्षो भवति यथा सङ्गतः प्रियया विलासभावेङ्गितवाक्यलीला माधुर्यविस्तारगुणोपपन्नः परस्परप्रेमनिरीक्षितेन समागमः कामकृतस्तु कार्यः। इति भारतीये नाट्यशास्त्रे सामान्याभिनयं नाम 22तम अध्यायस्य द्वितीयभागः समाप्तः। धन्यवादः।